ओम श्री गुरुभ्यो नमः। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ एकोनविंशमकं प्राचेतसकथानुवर्णनम्। पृतोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतौ धृतौ प्रचेतसो मां सुचेतसः सुतान् अजीजनस्त्वत्करुणाकुरानिव। पितृशिक्षा निरतस्य शासनात् भवत्तपस्या निरता दशापिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवन्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनाधृतः प्रकाशमासाद्य पुरः प्रचेतसा उपादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तत्तममी जलान्तरे भवन्तमासे विशतायुतं समाः भवत्सुखास्वादरसाधमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽभिपावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टिरुदञ्चितद्युतिः प्रचेतसां तावदयाचतामपि त्वमेव कारुण्यभराध्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरी सुतोऽसु दक्षो ननु तत्क्षणाच्छमां प्रयास्यथेति न्यगतो मुदैवतान् ततश्च ते भूतलरोधिनस्तरु क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान् तनयामवाप्यता त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीशवातालयनाथ पाहि मां नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।